अथ श्री बाराह स्तोत्रम् चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुमिहितं विष्णुं वन्दे वाराहरूपिणम्। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तारो माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम्। रसातलगतां भूमिं गजः कमलिनीमिव उद्दधारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारावतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारमहितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकामहितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुमिहितं विष्णुं वन्दे वाराहरूपिणम्। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तारो माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम्। रसातलगतां भूमिं गजः कमलिनीमिव उद्दधारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारावतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारमहितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकामहितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुमिहितं विष्णुं वन्दे वाराहरूपिणम्। नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन्
परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम् तत्त्वमसीति वक्तारो माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम् रसात्तलगतां भूमिं गजः कमलिनीमिव उद्दधारहितं विष्णुं वन्दे वाराहरूपिणम् अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम् धर्मोद्धारावतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम् अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारमहितं विष्णुं वन्दे वाराहरूपिणम् सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकामहितं विष्णुं वन्दे वाराहरूपिणम् चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुमहितं विष्णुं वन्दे वाराहरूपिणम् नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम् तत्त्वमसीति वक्तारो माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम् रसात्तलगतां भूमिं गजः कमलिनीमिव उद्दधारहितं विष्णुं वन्दे वाराहरूपिणम् अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम् धर्मोद्धारावतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम् अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारमहितं विष्णुं वन्दे वाराहरूपिणम् सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकामहितं विष्णुं वन्दे वाराहरूपिणम् चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुमहितं विष्णुं वन्दे वाराहरूपिणम् नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम् तत्त्वमसीति वक्तारो माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम् रसात्तलगतां भूमिं
गजः कमलिनीमिव उद्दधारहितं विष्णुं वन्दे वाराहरूपिणम् अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम् धर्मोद्धारावतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम् अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारमहितं विष्णुं वन्दे वाराहरूपिणम् सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकामहितं विष्णुं वन्दे वाराहरूपिणम् चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुमहितं विष्णुं वन्दे वाराहरूपिणम् नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम् तत्त्वमसीति वक्तारो माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम् रसातलगतां भूमिं गजः कमलिनीमिव उद्दधारहितं विष्णुं वन्दे वाराहरूपिणम् अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम् धर्मोद्धारावतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम् अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारमहितं विष्णुं वन्दे वाराहरूपिणम् सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकामहितं विष्णुं वन्दे वाराहरूपिणम् चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुमहितं विष्णुं वन्दे वाराहरूपिणम् नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम् तत्त्वमसीति वक्तारो माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम् रसातलगतां भूमिं गजः कमलिनीमिव उद्दधारहितं विष्णुं वन्दे वाराहरूपिणम् अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्
धर्मोद्धारावतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम् अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारमहितं विष्णुं वन्दे वाराहरूपिणम् सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकामहितं विष्णुं वन्दे वाराहरूपिणम् चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुमहितं विष्णुं वन्दे वाराहरूपिणम् नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम् तत्त्वमसीति वक्तारो माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम् रसातलगतां भूमिं गजः कमलिनीमिव उद्दधारहितं विष्णुं वन्दे वाराहरूपिणम् अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम् धर्मोद्धारावतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम् अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारमहितं विष्णुं वन्दे वाराहरूपिणम् सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकामहितं विष्णुं वन्दे वाराहरूपिणम् चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुमहितं विष्णुं वन्दे वाराहरूपिणम् नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम् तत्त्वमसीति वक्तारो माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम् रसातलगतां भूमिं गजः कमलिनीमिव उद्दधारहितं विष्णुं वन्दे वाराहरूपिणम् अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम् धर्मोद्धारावतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम् अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारमहितं विष्णुं
वन्दे वाराहरूपिणम् सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकामहितं विष्णुं वन्दे वाराहरूपिणम् चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुमहितं विष्णुं वन्दे वाराहरूपिणम् नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम् तत्त्वमसीति वक्तारो माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम् रसातलगतां भूमिं गजः कमलिनीमिव उद्दधारहितं विष्णुं वन्दे वाराहरूपिणम् अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम् धर्मोद्धारावतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम् अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारमहितं विष्णुं वन्दे वाराहरूपिणम् सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकामहितं विष्णुं वन्दे वाराहरूपिणम् चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुमहितं विष्णुं वन्दे वाराहरूपिणम् नेति नेति श्रुतिर्ब्रूते यस्य रूपं विनिर्णयन् परब्रह्महितं विष्णुं वन्दे वाराहरूपिणम् तत्त्वमसीति वक्तारो माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम् रसातलगतां भूमिं गजः कमलिनीमिव उद्दधारहितं विष्णुं वन्दे वाराहरूपिणम् अवधीद्यो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम् धर्मोद्धारावतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम् अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारमहितं विष्णुं वन्दे वाराहरूपिणम् सदैवाक्लिष्टकर्माणं जगतस्थितिहेतवे भवनौकामहितं विष्णुं वन्दे वाराहरूपिणम्।